ॐ श्रीमन्महागणाधिपतये नमः ॐ श्रीमन्महागणाधिपतये नमः श्रीमहासरस्वत्यै नमः श्रीमहासरस्वत्यै नमः श्रीगुरुभ्यो नमः श्रीगुरुभ्यो नमः हरिः ॐ हरिः ॐ तनीयां सम्पांसुम् तनीयां सम्पां सुं तनीयां सम्पां सु तनीयां सम्पां सुं तव चरण तव चरण तव चरण तव चरण पङ्केरुहभवं पङ्केरुह भवं पङ्केरुह भवं पङ्केरुह भवम् तनीयां सं पां सु तनीयां संपां सु तनीयां सं पां तनीयां सं पां सुव चरण तव चरण तव चरण तव चरण पङ्केरुह भवम् पङ्केरुह भवं पङ्केरुह भवम् पङ्केरुह भवम् विरिञ्चिः सञ्चिन्वन् विरिञ्चिः सञ्चिन्वन् विरिञ्चिस् विरिञ्चिः सञ्चिन्वन् विरिञ्चिस्सञ्चिन्वन् विरचयति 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 लोकानविकलम् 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 विरिञ्चिः सञ्चिन्वन् विरिञ्चिः सञ्चिन्वन् विरिञ्चिः सञ्चिन्वन् विरिञ्चिस्सञ्चिन्वन् विरचयति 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 लोकानविकलम् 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 वहत्येनं शौरिः वहत्येनं शौरिः वहत्येनं शौरिः वहत्येनं शौरिः कथमपि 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 सहस्रेण शिरसा सहस्रेण शिरसां सहस्रेण शिरसां सहस्रेण शिरसां वहत्येनं शौरिः वहत्येनं शौरिः वहत्येनं शौरिः हत्येन शौरिः कथमपि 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 सहस्रेण शिरसा सहस्रेण शिरसां सहस्रेण शिरसां सहस्रेण शिरसां हरः संक्षुद्यैनं हरः संक्षुद्यैनम् हरः संक्षुद्यैनं भजति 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 भसितो धूलनविधिं भसितो धूलनविधिं भसितो धूलनविधिं भसितोद्धूलनविधिम् हरः संक्षुद्यैनम् हरः संक्षुद्यैनम् हरः संक्षुद्यैनम् हरः संक्षुद्यैनम् भजति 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 भसितोद्धूलनविधिम् भसितोद्धूलनविधिम् भसितो धूलनविधिं भसितो धूलनविधिं तनीयां सम्पां सुन्तव चरणपङ्केरुह भवम् तनीयां संपां सुन्तव चरणपङ्केरुह भवम् तनीयां संपां सुन्तव चरणपङ्केरुह तनीयां सम् सुन्तव चरणपङ्के रुहभवम् तनीयां सम्पां सुन्तव चरणपङ्के रुहभवम् तनीयां सम्पां सुन्तव चरणपङ्के रुहभवम् विरिञ्चि सञ्चिन्वन् विरचयति लोकान विकलम् विरिञ्चिस्सञ्चिन्वन् विरचयति लोकानविकलम् विरिञ्चिस्सञ्चिन्वन् विरचयति लोकानविकलम् विरिञ्चिस्सञ्चिन्वन् विरचयति लोकानविकलम् वहत्येनं शौरिः कथमपि सहस्रेण शिरसाम् वहत् त्येनं शौर्यः कथमपि सहस्रेण शिरसां वहत्येनं शौर्यः कथमपि सहस्रेण शिरसां वहत्येनं शौर्यः कथमपि सहस्रेण शिरसाम् हरः संक्षुद्यैनं भजति भसितोद्धूलन विधिम् हरः संक्षुद्यैनं भजति भसितोद्धूलनविधिम् हरः संक्षुद्यैनं भजति भसितोद्धूलन विधिम् हरः संशुद्यैनं भजति भसितोद्धूलनविधिम् तनीयाम् सम्पां सुन्तव चरणपङ्केरुह भवम् तनीयाम् संपां सुन्तव चरणपङ्केरुह भवम् तनीयाम् संपां सुन्तव चरणपङ्केरुह भवम् तनीयां शम्पां सुन्तव चरणपङ्केरुहभवम् विरिञ्चिः सञ्चिन्वन् विरचयति लोकानविकलम् विरिञ्चिः सञ्चिन्वन् विरचयति लोकानविकलम् विरिञ्चिः सञ्चिन्वन् विरचयति लोकानविकलम् विरिञ्चिः सञ्चिन्वन् विरचयति लोकानविकलम् हत्येनं शौरेः कथमपि सहस्रेण शिरसाम् वहत्येनं शौर्यः कथमपि सहस्रेण शिरसां वहत्येनं शौर्यः कथमपि सहस्रेण शिरसां वहत्येनं शौर्यः कथमपि सहस्रेण शिरसाम् ैनं भजति भसितो धूलनविधिम् हर संक्षुद्यैनं भजति भसितों हर संक्षुद्यैनं भजति भसितो धूलन विधिं हर संशुद्धैनं भजति भसितो धूलनविधिं सौन्दर्यलहरि लोनि र्लोकानि मनम् इसेक ఉచ్చారణ ఒక్కసారి చూసుకున్నట్టయితే తనీయాం సంపాం పాం సుంతవ పంకేరుహభవం తనీయాం సంపాం పాం సుంత వరణ పంకేరుహభవం పాం సుంతవ అన్నప్పుడు కూడా సుం అని చెప్పకూడదు పాం సుంతవ తనీయాం సంపాం పాం సుంతవ చరణ పంకేరుహభవం

సహస్రేణ శిర సాక్షుద్జతి భసిం హర సంక్షునం భతో ధూల విధిం ఇక్కడ కొన్ని పాఠాంతరాల్లో హర సంక్షుద్యైనం అనున్న చోట సంక్షుద్యై ద్యై అనే అక్షరానికి ఒత్తు ఉండడం కనిపిస్తోంది కొన్ని చోట్ల సంక్షుభ్యైనం కూడా ఉన్నది కానీ మన పాఠంలో మనం చెప్పుకుంటూ ఉన్నది హర సంక్షుద్ధ్యైనం ఎక్కువ మంది ఆమోదించినటువంటి పాఠం ఇది హర సంక్షుద్ధ్యైనం ఒత్తు లేకుండా చెప్పడం భా భావత్తు చెప్పాలి భసితో ధూలన విధిం అని ఉచ్చరించవలసి ఉంటుంది స్వస్తి